तव यद्युदयो न स्यादन्धं जगदिदं भवे न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टिमन्त्रयज्ञतपक्रिया त्वत्प्रसादादवाव्याप्यन्ते ब्रह्मक्षत्रविषाङ्गणैः यदहर्ब्रह्मणा प्रोक्तं सहस्रयुगसम्मितं तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्मन्तराणां सर्वेषामीश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिसृतः संवर्तकाग्निः त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वद्दीधिति समुत्पन्नाः नानावर्णा महाघना सैरावताशनय कुर्वन्त्या भूतसंप्लवम् कृत्वा द्वादशधात्मानं द्वादिशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनसूक्ष्मं प्रभुस्त्वं ब्रह्मशाश्वतम् त्वं हंससविता भानुरंशुमाली वृषाकपिः विवस्वान्मिहिरः पूषामित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवं पतिः मार्ताण्डोर्को रविः सूर्यशरण्यो दिनकृत्तथा दिवाकर सप्त सप्तिर्धाम केशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसि सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विन्नो नहं कारीतं लक्ष्मीर्भजते नरम् न तेषामापद सन्ति नाधयो व्याधयस्तथा एतवानन्यमनस कुर्वन्त्यर्चनवन्दनम् सर्वरोगैर्विरहिता सर्वपापविवर्जिता त्वद्भावभक्त्या सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुमभितः श्रद्धयार्हसि ये च तेऽनुचरा सर्वे पादोपान्तं समाश्रिता माठरारुणदण्डाद्यास्तां स्यान् वन्दे शनिक्षुभान् क्षुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा समस्यामि पातु मां शरणागतम् इति श्रीमन्महाभारते अरण्यपर्वाणि आदित्यस्तोत्रं सम्पूर्णम्। तव यद्युदयो न स्यादन्धं जगदिदं भवे न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टिमन्त्रयज्ञतपक्रिया त्वत्प्रसादादवाव्याप्यन्ते ब्रह्मक्षत्रविषाङ्गणैः।
यदहर् ब्रह्मणा प्रोक्तं सहस्रयुगसम्मितं तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्मन्तराणां सर्वेषामीश्वराणां त्वमीश्वरः संहारकाले संप्राप्ते तव क्रोध विनिसृतः संवर्तकाग्निः त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वद्दीधिति समुत्पन्नाः नानावर्णा महाघना सैरावताशनय कुर्वन्त्या भूतसंप्लवम् कृत्वा द्वादशधात्मानं द्वादिशादित्यतां गतः संहृत्यै कार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनसूक्ष्मं प्रभुस्त्वं ब्रह्मशाश्वतम् त्वं हंस सविता भानुरंशुमाली वृषाकपिः विवस्वान्मिहिरः पूषामित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवं पतिः मार्ताण्डोर्को रविः सूर्यशरण्यो दिनकृत्तथा दिवाकर सप्त सप्तिर्धाम केशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसि सप्तम्याम् अथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विन्नो नहं कारीतं लक्ष्मीर्भजते नरम् न तेषामापद सन्ति नाधयो व्याधयस्तथा एतवानन्यमनस कुर्वन्त्यर्चनवन्दनम् सर्वरोगैर्विरहिता सर्वपापविवर्जिता त्वद्भावभक्त्या सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुमभितः श्रद्धयार्हसि ये च तेऽनुचरा सर्वे पादोपान्तं समाश्रिता माठरारुणदण्डाद्यास्तां स्यान् वन्दे शनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा समस्यामि पातु मां शरणागतम् इति श्रीमन्महाभारते अरण्यपर्वाणि आदित्यस्तोत्रं सम्पूर्णम्।